ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति। यो अग्निरायतनं वेद आयतनवान् भवति। अपो वा अग्निरायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। वायुर्वा अपामायतनम् आयतनवान् भवति। यो वायोरायतनं वेद आयतनवान् भवति। अपो वै वायोरायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। असो वै तपानपामायतनम् आयतनवान् भवति। यो अमुष्य तपत आयतनं वेद आयतनवान् भवति। अपो वा अमुष्य तपत आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। चन्द्रमा वा अपामायतनम् आयतनवान् भवति। यश्चन्द्रमस आयतनं वेद आयतनवान् भवति। अपो वै चन्द्रमस आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। नक्षत्राणि वा अपामायतनम् आयतनवान् भवति। यो नक्षत्रनमायतनं वेद आयतनवान् भवति। अपो वै नक्षत्रनमायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। पर्जन्यो वा अपामायतनम् आयतनवान् भवति। यः पर्जन्यस्य आयतनं वेद आयतनवान् भवति। अपो वै पर्जन्यस्य आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। संवत्सरो वा अपामायतनम् आयतनवान् भवति। यः संवत्सरस्य आयतनं वेद आयतनवान् भवति। अपो वै संवत्सरस्य आयतनम् आयतनवान् भवति। य एवं वेद योऽप्सु नवं प्रतिष्ठितं वेद प्रत्यये तिष्ठति। ॐ राजाधिराज प्रसह्य साहिने
नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो वदातु कुबेराय वै श्रवणाय महाराजाय